हे श्रीकृष्ण तमें मरी साथ बोलजो श्री यमुनाष्टक नमा यमुनाहम सकल सिद्धि तुम मुदा मुरारी पदपंकज स्फुद मंदूत्क तटस्थ मोद प्रकटमोदपुष्पाबुना सुरासुरसुपूजित स्मर पिता श्रिय बिभ्रतिम कलिन्दगिरिमस्तके मतद मन्दपूरोज्ज्वला विलासगमनो लसत प्रकटगण्यशैलोन्नता सघोषगतिदन्तुरा समधिरुधृदोलोत्तमा मुकुन्दरतिवर्धिनी जयति पद्मबन्धोः सुता पुवम्भुवनपावनी मधी प्रियाभिरिवसेवितां सुखमयूरहंसादिभिः तरङ्गभुजकङ्कणं प्रकटमुक्तिका वालुका नितम्बतटसुन्दरीं नमतकृष्णतूर्यप्रियाम् अनन्तगुणभूषिते शिवविरञ्चिदेवस्तुते धनाधननिभे सदा ध्रुवराशराभीष्टदे विशुद्धमथुरातटे सकलगोपगोपीवृते कृपाजलदि संसृते मम मनः सुखभावय यया चरणपद्मजा मुररिपोः प्रियं भावुका समागमनतो भवत सकलसिद्धिदासेवतां तया सदृशता मियात कमलजा सपत् निवयत हरिप्रियकलिन्दया मनसि मे सदस्थीयताम् नमोऽस्तु यमुने सदा तव चरित्रमत्यद्भुतं न जातु यं भवति ते पयपानतः यमोऽपि भगिनीसुतान् कथमुहन्ति दुष्टानपि प्रियो भवति सेवनात् तव हरेर्यथा गोपिकाः ममास्तु तव सन्निधो तनु नवत्वमेतावता न दुर्लभतमारति मुररिपो मुकुन्दप्रिये प्रिये तव लालना परम सङ्गमात् तवैव भुविकीर्तिता न तु कदापि पुष्टि स्थितै स्तुतिं तव करोति कः कमलजासपत्नीप्रिये हरेर्यदनुसेवया भवति सौख्यमामोक्षतः मोक्षतः इयं तव कथाधिका सकलगोपिका सङ्गम स्मरश्रमजनालूभिः सकलगात्रजे सङ्गमः तवाष्टकमिदं मुद्धा पठति सूरसुते सदा समस्तदुरितक्षयो भवति वै मुकुन्दे रतिः तया सकलसिद्धयो मुररिपुश्च सन्तुष्यति स्वभावविजयो भवेत् वदति वल्लभश्रीहरे इति श्रीमद्वल्लभाचार्यविरचितं શ્રી યમનાષ્ટક સ્તોત્રમ સંપૂર્ણમ ભૂલચૂક થઈ હોય તો માફ કરશો જય શ્રી કૃષ્ણ